ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ चतुर्थं स्कन्धः। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृयुस्वधां च स्वाहां हविर्भुजि स्वसतीं गिरिशेश्वर दंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिताः कृतस्तूर्यघोषाः पुष्पोत्करान् प्रबभुषुर्नुनुस्फुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुन्यहयतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुकुरकम्पमुदीक्ष्य च त्वां भीतस्त्वया याथ जगदे मृदुहासभाजा भीत्यालमङ्ग भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन् विवह मन्मातसन्त्विह जुषुध्वमिति ब्रुवाणः त्वं विस्यमेन परितस्तुवताम तैषां प्रादर्श्यस्वपरिचारककातराक्षीः सम्मोहनाय मिलिता मदना दयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जुगृहुस्त्र पयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीन्ताम् दृष्ट्वोर्वशीन् तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्दः नात्यादृतस्त्वयि च कष्टम शान्तिरासीत् येन व्यरुन्धस भवन्तनुमेव सर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धे क्रुद्धेशमर्दितमकः स तु कृत्त शीर्षः देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितः क्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं दशं दशकं ध्रुवचरितवर्णनं
उत्तानपादनुपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्निरतामभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचि पुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुतोधिरक्षन् आचिक्षिपे किल शिशुसुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवेशशंस आकर्ण्य सोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदयेन गरीङ्गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्च मासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूप निश्चित्रदशनिलीनमतेः पुरस्तात् आविर्बभूवित विभो गरुडान्धिरूढः आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यान्निमग्नमिव रूपरसायनेते दुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसिधरेण तथा धरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपैतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्य भारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदया धनदातु पेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन् ध्रुवपदे मुदितोऽयमास्ते एवं स्वयभृत्य जनपालनलोलधिस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौरादैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यन्यरौत्सीत्
सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दथोरुदण्डात् तत्यक्ताघे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः प्रथुरिति तापसोपदिष्टैः सूदात्यैः परिणुतभा विभूरिवीर्यः वेनार्त्या कबलितसम्पदन् धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवात्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभिस्तनुमधुदुहस्त्वम् आत्मानै यजति मकैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमखयेत्य नीचवेषः कृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुर्ति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहुषौ रुन्धाने कमलभवे कृतौ समाप्तौ साक्षात् त्वं मधुरिमुपैक्षता स्वयं स्वं तत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐचिष्ठा सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्कृतुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम 18 दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं 19 दशकं प्राचेतसकथानुवर्णनं पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतत्रुतौ प्रचेतसो नाम सुचेतसः प्रचेतसो नाम सुचेतसः अजीजनत्वत्करुणाङ्गुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तट्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवतीर्थमिदं समागतः भवो भवेत् सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवन् जपन्तस्तममी जलान्तरे स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वारसाधमीश्वयान् भवत्सुखास्वादरसादमीश्वयान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मयात्ययौ पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मसाय्ययौ कृपाबलेनैव पुरः प्रचेतसां
प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुध्वंशुभिः भुजाभिरष्टाभिरुदञ्चितत्युतिः प्रचेतसान्तावदया च तापमी प्रचेतसान्तावदया च तापमपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगतो मुदैव तान् ततश्च ते रोदिनस्तरून् ततश्च ते भूतलरोदिनस्तरून् क्रुद्धा दहन्तो द्रुहिणेन वारिताः धूमश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।